वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अस्मि। अद्य लघुमञ्जूषायां तृतीयः पाठ्यांशः धात्वर्थनिरूपणे तृतीयः पाठ्यांशः मया अध्याप्यते। तत्र तृतीयः पाठ्यांशः एवं वर्तते। अत्र फलव्यापारयोः इति वाक्यम् आरभ्य निरसनीयेत्याहुः इति वाक्यपर्यन्तं यो भागः मञ्जूषायां धात्वर्थनिरूपणे वर्तते सः भागः तृतीय पाठ्यांशरूपेण मया स्वीकृतः। सः भागः इदानीं मया अध्याप्यते। अस्य पाठस्य एते मुख्याः अंशाः भवन्ति। दीक्षितादिमते धातोः फले व्यापारे च पृथक् शक्तिः स्वीक्रियते। द्वितीयार्थकर्मणः फले अन्वयः यदि पृथक् शक्तिः नाङ्गीक्रियते फलावच्छिन्न व्यापारे एव शक्तिः अङ्गीक्रियते तदा फलस्य पदार्थैकदेशतया तत्र द्वितीयार्थकर्मणः अन्वयो न स्यात्। पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायात्। परेषां यजेता इत्यादाविव एकपदोपस्थाप्ययोरपि परस्परम् अन्वयः अङ्गीक्रियते। गमनं न व्यापारः इति प्रयोगस्य साधुता दीक्षितादिमते वार्यते। एवं फलत्वं नाम किम् इत्युक्तौ कर्तृप्रत्ययसमभिव्याहारे तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेष्यतानिरूपित प्रकारतावत्वं फलत्वमिति फलत्वपरिष्कारः अत्र वर्तते। एवं वृक्षात् पर्णं पतति इत्यादौ पतधातोः को अर्थः इत्युक्तौ विभागजन्यसंयोगः पतत्यर्थः इति निरूप्यते। तत्र फलत्वपरिष्कारे विशेषण विशेष्य दलद्वयम् अत्र विभागसंयोगयोः फलत्ववारणाय निवेशितमिति मन्तव्यम्। एवं कर्मप्रत्ययसमभिव्याहारे फलस्य विशेषता वर्तते। एवं रीत्या फले व्यापारे च पृथक् शक्तिः अङ्गीक्रियते दीक्षितादिभिः। परन्तु नागेशमते धातोः फलव्यापारयोः विशिष्टैव शक्तिः एका शक्तिः विशिष्टशक्तावेव लाघवम् इत्यपि निरूप्यते। धातोः फले व्यापारे च शक्तिः इत्यत्र व्याकरणशास्त्रे केषामपि विप्रतिपत्तिः नास्ति। परन्तु फलव्यापारयोः पृथक् शक्तिर्वा विशिष्टशक्तिर्वा इत्यत्रैव मतभेदः अस्ति। तत्र दीक्षितादिमते धातोः फले व्यापारे च पृथक् शक्तिः अङ्गीक्रियते। अत एव चैत्रस्तण्डुलं पचति इत्यत्र द्वितीयार्थकर्मणः तण्डुलस्य विक्लित्तिरूप फले अन्वयः भवति। यदि फलावच्छिन्न व्यापारे धातोः शक्तिः अङ्गीक्रियते तदा किं भवति? फलं पदार्थ एकदेशः भवति। यतः धात्वर्थः फलावच्छिन्न व्यापारः तत्र एकदेशः फलं फले एकदेशे फले द्वितीयार्थकर्मणः अन्वयो न स्यात्। पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायात्। तर्हि दीक्षितमते एका शंका वर्तते। तत्र
एकस्य धातोः फले व्यापारे च पृथक् शक्तिः अंगीक्रियते। एकपदोपस्थाप्ययोः फलव्यापारयोः परस्परम् अन्वयः कथं वा भवति? यतः पृथक् पदोपस्थाप्ययोरेव परस्परम् अन्वयः इत्युक्तौ परेषां मते यथा यजेता इत्यादौ एकस्य आख्यातस्य वाक्ययोः कृतीष्टसाधनत्वयोः यथा परस्परम् अन्वयः अंगीक्रियते तथा अत्रापि परस्परम् अन्वयः अंगीक्रियते। एकपदोपस्थाप्ययोरपि एकधातूपस्थाप्ययोरपि फलव्यापारयोः परस्परम् अन्वयः अंगीक्रियते न कोऽपि दोषः इति। यदि फले व्यापारे च पृथक् शक्तिः अंगीक्रियते तदानीं गमनं न व्यापारः इति प्रयोगः साधुर्भवेत्। यतः गमनमित्युक्तौ फलं भवति, उत्तरदेशसंयोगः फलमपि भवति, व्यापारोऽपि भवति। तत्र फलात्मकगमने व्यापारभेदस्य सत्वात् गमनं न व्यापारः इति स्यात् इत्युक्तौ तस्य प्रयोगस्य साधुत्वम् अस्मिन् पाठ्यांशे वार्यते। तत्रैव अयं विषयः मया विव्रियते। एवं फलत्वं नाम किम् इत्युक्तौ कर्तृप्रत्ययसमभिव्याहारे तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेष्यतानिरूपित प्रकारतावत्वं फलत्वमिति परिष्कारः अस्ति। सोऽपि विव्रियते अस्मिन् पाठ्यांशे। अत्र तद्धात्वर्थजन्यत्वे सति इति विशेषणदलमस्ति, तद्धात्वर्थनिष्ठ विशेष्यतानिरूपित प्रकारतावत्वम् इति विशेषदलमस्ति। विशेषणदलस्य विशेषदलस्य च किं प्रयोजनमित्यपि मया विव्रियते। तत्र पतधातोः विभागजन्यसंयोगः अर्थः, विभागजन्यसंयोगः पतत्यर्थः फलात्मकः फलस्वरूपः। तत्र विभागे संयोगे च फलत्ववारणाय, यतः विभागजन्यसंयोगस्य फलत्वम् इष्टं, केवलविभागस्य वा केवलसंयोगस्य वा फलत्वं नेष्टं, तत्र विभागे संयोगे च फलत्ववारणाय विशेषणविशेषदलोपादानमित्यपि मया निरूप्यते। एवम् अस्मिन् लक्षणे कर्तृप्रत्ययसमभिव्याहारे इत्युक्तं तस्य फलमपि मया विव्रियते। एवं कर्मप्रत्ययसमभिव्याहारे फलस्यैव विशेषता इष्टा, सोऽप्यंशः मया निरूप्यते। नागेशमते तु धातोः फलव्यापारयोः विशिष्टैव शक्तिः एका शक्तिः न तु पृथक् शक्तिः, विशिष्टशक्तावेव लाघवमित्यपि मया अस्मिन् पाठ्यांशे निरूप्यते। धातोः फले व्यापारे च पृथक् पृथक् शक्तिः अंगीक्रियते दीक्षितादिभिः। नागेशेन तु फलावच्छिन्न व्यापारे विशिष्टे शक्तिः, फलविशिष्ट व्यापारे शक्तिः एकैव शक्तिः। पृथक् शक्तिः अंगीकरणादेव तण्डुलं पचति इत्यत्र द्वितीयार्धकर्मणः फले अन्वयः संभवति इति दीक्षितादिभिः उच्यते। पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायः। पचधातोः यदि फलविशिष्टव्यापारः अर्थः स्यात् तर्हि तत्र फलम् एकदेशः भवति। विक्लित्यनुकूल व्यापारः यदि वाच्यः भवति धातुना तदा विक्लित्यरूपफलम् एकदेशः भवति। एकदेशे फले विक्लित्तौ तण्डुलरूपकर्मणः पदार्थस्य अन्वयः कथं वा भवेत्? अतः विषकलितरूपेण फले व्यापारे च पृथक् शक्तिः अंगीकर्तव्या। तदानीं फलस्यापि पदार्थत्वेन पदार्थैकदेशत्वाभावेन तत्र
तण्डुलरूपकर्मणः अन्वयः सिद्ध्यति। अत्र इयं शङ्का उदेति, कुत्र परस्परम् अन्वयः इत्युक्तौ यत्र पदद्वयघटित आकाङ्क्षा वर्तते तत्र परस्परम् अन्वयः स्वीक्रियते। नाम पदद्वयोपस्थाप्ययोरेव परस्परम् अन्वयः इति। उदाहरणार्थं घटमानयायि इति वाक्यमस्ति। घटम् इत्युक्तौ घटम् इति पदम् अथवा घटम् इति पदम् आनया इति पदेन साकाङ्क्षं वर्तते। एवम् आनया इति क्रियापदं घटम् इति पदेन साकाङ्क्षं वर्तते। अतः घटकर्मकम् आनयनम् इति बोधः जायते। तत्र घटम् आनया इति भिन्न पदद्वयोपस्थाप्ययोः परस्परमन्वयः दृश्यते। अत्र एकमेव पदं धातुः। तत्र एकपदोपस्थाप्ययोः परस्परमन्वयः कथं वा भवितुमर्हति? पदद्वयघटित आकाङ्क्षायाः अभावात् इत्युक्तौ अस्याः शङ्कायाः इदं समाधानं व्युत्पत्तिवैचित्र्यात् इति। व्युत्पत्तिवैचित्र्यादेव एकपदोपस्थाप्ययोरपि नाम एकधातूपस्थाप्ययोरपि फलव्यापारयोः परस्परमन्वयः भवत्येव। अर्थात् पदद्वयोपस्थाप्ययोरेव परस्परमन्वयः इति नियमः धातुभिन्नविषयक एव इति स्वीकर्तव्यम्। एकपदोपस्थाप्ययोः परस्परम् अन्वयः कथं वा भवति इत्युक्तौ दीक्षितादिभिः उच्यते। यथा नैयायिकमते यजेता इत्यादौ एकलिङ्गुपस्थाप्ययोरपि कृतीष्टसाधनत्वयोः परस्परम् अन्वयः वर्तते। तत्र कृतौ यागादिकृतौ इष्टसाधनत्वं भासते, कृतौ वर्तमानत्वमपि भासते। मदिष्ट साधनीभूता इयं कृतिः इत्यादि रीत्या। एवञ्च एकेन लिङ्गा उपस्थाप्ययोः कृतीष्टसाधनत्वयोः यथा परस्परम् अन्वयः दृश्यते एवमेव एकधातूपस्थाप्ययोरपि फलव्यापारयोः परस्परम् अन्वयः अस्माकम् अभिमतः। परस्परम् अन्वयात् फलानुकूलः व्यापारः इति वा फलजनको व्यापारः इति वा अर्थः सिद्ध्यति। यदि फलानुकूल व्यापारे शक्तिः अंगीक्रियते तर्हि गौरवं दोषः। कुतः इति चेत् कर्तृकर्म तिङ्स्थले फलावच्छिन्न व्यापारे शक्तिः वक्तव्या। नाम फलविशेषणक व्यापारविशेष्यक शब्दबोधः तत्र अभिमतः। कुत्र? कर्तृतिङ्स्थले कर्मतिङ्स्थले दीक्षितमतरीत्या मया उच्यते। कर्तृतिङ्स्थलमित्युक्तौ चैत्रः तण्डुलं पचति इति स्थलं। तत्र चैत्रकर्तृकः तण्डुलकर्मकः विक्लित्यनुकूलव्यापारः इति शब्दबोधः जायते। एवं कर्मतिङ्स्थलेपि नाम चैत्रेण तण्डुलः पच्यते इत्यत्रापि
फलविशेषणक व्यापारविशेष्यक बोधः दीक्षितादीनाम् अभिमतः तद्रीत्या उच्यते। नागेशमतरीत्या तु कर्मतिङ्स्थलेपि नाम चैत्रेण तण्डुलः पच्यते इत्यत्रापि फलविशेषकबोधः अभिमतः नागेशमते। भवतु फलावच्छिन्न व्यापारे शक्तिस्तु अवश्यम् अंगीकर्तव्या कर्तृतिङ्स्थलाभिप्रायेण। व्यापारावच्छिन्न फलेपि शक्तिः अवश्यम् अंगीकर्तव्या। कुत्र इत्युक्तौ चैत्रेण तण्डुलः पच्यते इति कर्मतिङ्स्थले वा भवतु अथवा उभयवादिसम्मत कर्मकृत्स्थले। तत्र पक्वः तण्डुलः इत्यादि स्थले तत्र व्यापारविशेषणक फलविशेष्यक बोधः अभिमतः। अतः तादृश बोध अनुपपत्या अवश्यं व्यापारावच्छिन्न फलेपि धातोः शक्तिः अवश्यम् अंगीकर्तव्या। एवञ्च विशिष्टशक्तौ फलावच्छिन्न व्यापारे शक्तिः व्यापारावच्छिन्न फले शक्तिः नाम फलविशेषणक व्यापारे शक्तिः व्यापार विशेषणक फले शक्तिः इति अवश्यं स्वीकर्तव्यं भवति। तदानीं किं भवति शक्यतावच्छेदक गौरवं भवति। यदि फलावच्छिन्न व्यापारे शक्तिः अंगीक्रियते तदानीं फलावच्छिन्न व्यापारः शक्यः भवति। फलावच्छिन्न व्यापारत्वं शक्यतावच्छेदकं भवति। एवं पक्वः तण्डुलः इत्यादि कर्मकृत् स्थलाभिप्रायेण व्यापार विशेषणक फले शक्तिः अंगीकृता किल। अतः व्यापारावच्छिन्न फले शक्तिः व्यापारावच्छिन्न फलं शक्यं व्यापारावच्छिन्न फलत्वं शक्यतावच्छेदकं भवति। एवञ्च फलावच्छिन्न व्यापारत्वं एकः गुरुधर्मः शक्यतावच्छेदकः व्यापारावच्छिन्न फलत्वं एकः गुरुधर्मः शक्यतावच्छेदकः इति कृत्वा गुरु शक्यतावच्छेदकक शक्तिद्वय कल्पनापत्तिः दोषः विशिष्टशक्तिवादिनां नागेशोपाध्यायानां मते। नाम फलावच्छिन्न व्यापारत्व शक्यतावच्छेदकक फलावच्छिन्न व्यापारे शक्तिः व्यापारावच्छिन्न फलत्व शक्यतावच्छेदकक व्यापारावच्छिन्न फले शक्तिः इति गुरु शक्यतावच्छेदकक शक्तिद्वय कल्पनापत्तिः दोषः। पृथक् शक्तिवादी मते तु नाम धातोः फले व्यापारे च पृथक् पृथक् शक्तिः इति अंगीकर्तॄणां मते किं शक्यतावच्छेदकं केवलं व्यापारत्वं शक्यतावच्छेदकं फलत्वं च शक्यतावच्छेदकमिति लाघवं वर्तते। अतः दीक्षितादिभिः फले व्यापारे च धातोः पृथक् शक्तिः अंगीक्रियते। दीक्षितादिभिः धातोः फले व्यापारे च पृथक् शक्तिः अंगीक्रियते इति उपपादितं किल। तर्हि तेषां मते एकः दोषः आपतति। पृथक् शक्तौ गमनं न व्यापारः इति प्रयोगापत्तिः दोषः। यतः गमनम् इत्युक्तौ तत्र गम्लु धातोः संयोगः अर्थः फलं तदनुकूल व्यापारः अर्थः पृथक् पृथक् शक्तिः अंगीकृता। तत्र संयोगात्मक गमनरूपे फले
व्यापारभेदः वर्तते। गमनं घटो नपटः इति प्रतीतिः वर्तते वा न वा? घटे पटभेदः वर्तते वा न वा? तथैव गमने गमने इत्युक्तौ संयोगोऽपि भवितुमर्हति, तदनुकूलव्यापारोऽपि भवितुमर्हति। अतः संयोगरूपगमनं यदि स्वीक्रियते तस्मिन् फले व्यापारभेदः वर्तते। अतः गमनं न व्यापारः इति प्रयोगापत्तिः दीक्षितादीनां मते। मञ्जूषाकाराणां मते तु अयं दोषः नास्ति। यतः तत्र धातोः कुत्र शक्तिः? फलावच्छिन्न व्यापारे शक्तिः। गमनमित्युक्तौ फलावच्छिन्न व्यापारः अर्थः। एवञ्च फलावच्छिन्न व्यापाररूपे गमने व्यापारभेदः नास्ति। अतः गमनं न व्यापारः इति प्रयोगस्य आपत्तिः नास्ति। घटो नपटः इति प्रतीतिः वर्तते, घटो न घटः इति प्रतीतिः न वर्तते। घटे घटभेदः वर्तते वा? तथैव गमनम् इत्युक्तौ फलावच्छिन्न व्यापारः अर्थः। फलावच्छिन्न व्यापारे गमने गमनभेदः नास्ति, व्यापारभेदः नास्ति इति कृत्वा तत्र आपत्तिः दातुं नैव शक्यते। फलावच्छिन्न व्यापारस्य गमनपदार्थत्वे फले व्यापारभेदः अन्वेतुं नैव शक्यते। यतः तत्र फलावच्छिन्न व्यापारस्य धात्वर्थत्वे गमनपदार्थत्वे फलं पदार्थैकदेशः भवति। पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायेन व्यापारभेदः कुत्र अन्वेति? व्यापारभेदस्य कुत्र अन्वयः कार्यः? पदार्थे एव अन्वयः कार्यः। पदार्थे इत्युक्तौ फलावच्छिन्न व्यापाररूप पदार्थे अन्वयः कार्यः, स च अन्वयः बाधितः। गमने व्यापाररूपे गमने व्यापारभेदस्य अभावात्। अतः विशिष्टशक्तौ गमनं न व्यापारः इति प्रयोगापत्तिः नास्ति। पृथक्शक्तिवादिनां मते तु अयं दोषः वर्तते इति आशंका वर्तते। तत्र इदं समाधानं पृथक्शक्तावपि न दोषः इति। तत्र हेतुः उच्यते, फलव्यापारयोः पृथगेव शक्तिः भवतु, परन्तु तत्र फलव्यापारौ अन्तरङ्गत्वात् प्रथमोपस्थितत्वात् परस्परं विशेषणताम् अनुभूयैव, नाम विशेषणविशेष्यभावम् अनुभूयैव अर्धान्तरान्वयिनौ इति अस्माभिः उच्यते, नाम दीक्षितादिभिः उच्यते। तत्र धातुवाच्यौ फलव्यापारौ परस्परं विशेषणविशेष्यभावं प्रथमतः अनुभवतः अन्तरङ्गत्वात्, न तु प्रथमत एव व्यापारभेदस्य अन्वयः तत्र नैव भवति। व्यापारभेदान्वयात् प्राक् इदं फलं विशेषणतया व्यापारे अन्वेति। नाम फलावच्छिन्न व्यापारः ज्ञातः, बुद्धः। तत्र फलावच्छिन्न व्यापारः इदानीम् अर्धान्तरेण इदानीम् अन्वेति, अर्धान्तरेण अन्वययोग्यः भवति। अर्धान्तरं व्यापारभेदः, व्यापारभेदः अस्मिन् परस्पर विशेषण विशेष्य भावं प्राप्तस्य
फलावच्छिन्नव्यापारस्य अयं व्यापारभेदः बाधितः इति कृत्वा गमनं न व्यापारः इति प्रयोगस्य आपत्तिः नास्ति। तदेव उच्यते प्रथमतः गम्यर्थः फलं गम्यर्थ व्यापार विशेषणतामेव अनुभवति न तु व्यापार भेद विशेष्यताम्। फलावच्छिन्न व्यापारः इति अर्थः ज्ञातः सत्यं, तत्र फले व्यापार भेदः कुतो नान्वेति इत्युक्तौ विशेषणत्वेन अन्विते अर्थे विशेषणान्तरान्वयः अव्युत्पन्नः। एकं वारं विशेषणत्वेन अन्वितः अर्थः इत्युक्तौ फलम्। इदं फलं व्यापारे विशेषणतया अन्वितम्। तस्मिन् विशेषणत्वेन अन्विते अर्थे फले विशेषणान्तरस्य व्यापारभेदस्य अन्वयः सुतराम् अव्युत्पन्नः। अतः कुत्र व्यापारभेदस्य अन्वयः कार्यः इत्युक्तौ फलावच्छिन्न व्यापारे एव अन्वयः कार्यः। फलावच्छिन्न व्यापारे च व्यापारभेदः बाधितः इति कृत्वा अस्य प्रयोगस्य गमनं न व्यापारः इति प्रयोगस्य आपत्तिः नास्ति। अतः दीक्षितमतेपि न कोऽपि दोषः। पुनः दीक्षितमते गमनं न व्यापारः इति प्रयोगस्य आपत्तिः दीयते। अयि भोः, भवद्भिः किमुक्तं? फलस्य व्यापारे विशेषणता दशायां विशेषणत्वाक्रान्तफले विशेषणान्तरस्य व्यापारभेदस्य अन्वयो न सम्भवति इति भवद्भिरुक्तं। सत्यम्, अङ्गीकृतं। परन्तु व्यापारस्य फलेपि विशेषणतया अन्वयः कुत्रचित् दृश्यते। इदानीमेव अस्माभिः उक्तं, कर्मकृत् स्थले पक्वः तण्डुलः इत्यादि कर्मकृत् स्थले व्यापार विशेषणक फल विशेषक बोधः सर्वेषाम् इष्टः, दीक्षितादीनामपि इष्टः, नागेशोपाध्यायानामपि इष्टः, सर्वेषाम् इष्टः। एवञ्च व्यापारस्य फले विशेषणत्वम् अङ्गीकृतं। तदानीं नाम व्यापारस्य फले विशेषणता दशायां किं विशेष्यं? फलमेव विशेष्यं। व्यापारावच्छिन्न फलं धात्वर्थः, तस्मिन् व्यापारभेदः वर्तते। नाम गमनम् इत्युक्तौ व्यापारावच्छिन्नं फलमर्थः, तस्मिन् व्यापारभेदः वर्तते इति कृत्वा पुनः गमनं न व्यापारः इति प्रयोगः कथं वार्यते इत्युक्तौ इदं समाधानं दीक्षितादिभिः उच्यते। क्वचित् कर्मकृत्प्रत्यय समव्यवहारे फलस्य विशेष्यत्वम् अस्तु नाम पक्वः तण्डुलः इत्यादि स्थले कर्मकृत्प्रत्यय समव्यवहार स्थले फलस्य विशेषतया भानं वर्तताम्। परन्तु उत्सर्गतः फलस्य व्यापारे विशेषणतयैव अन्वयः सर्वेषाम् इष्टः। फलस्य विशेषणतयैव व्यापारे विशेषणतयैव भानम् उत्सर्गतः अङ्गीक्रियते। एवञ्च कुत्रचित् कर्मकृत्प्रत्यय समव्यवहारे तथा अङ्गीकारेपि नाम फलस्य विशेषतया भानाङ्गीकारेपि प्रायशः सर्वत्र फलस्य विशेषणतयैव भानमिति कृत्वा गमनमित्युक्तौ फलावच्छिन्नव्यापारः अर्थः। फलावच्छिन्नव्यापारे च व्यापारभेदः बाधितः इति कृत्वा गमनं न व्यापारः इति प्रयोगस्य आपत्तिः दातुं नैव शक्यते। इदानीं
फलत्वपरिष्कारः प्रदर्श्यते। कर्तृप्रत्ययसमभिव्याहारे तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठविशेष्यतानिरूपितप्रकारतावत्वं फलत्वम् इति। समन्वयः क्रियते। चैत्रस्तण्डुलं पचति इत्यत्र पचधातोः विक्लित्यनुकूलव्यापारः अर्थः। इदं कर्तृप्रत्ययसमभिव्याहारस्थलं पचति इति कर्तृप्रत्ययः। अतः अत्र विक्लित्तिः फलं, विक्लित्तौ फलत्वं ईदृशं फलत्वं वर्तते। कथं? तद्धात्वर्थजन्यत्वं तत्र वर्तते। तद्धात्वर्थः इत्युक्तौ विक्लित्यनुकूल फूत्कारादिव्यापारः। विक्लित्यनुकूल फूत्कारादिव्यापारः अधिश्रयणात् आरभ्य अधश्रयणपर्यन्तं यः व्यापारसमूहः वर्तते सः व्यापारसमूहः तद्धात्वर्थः। तादृशव्यापारेण तण्डुले विक्लित्तिः जायते। अतः तद्धात्वर्थजन्यत्वं विक्लित्तौ वर्तते। एवं तादृश फूत्कारादिव्यापारे विक्लित्तिः फलं विशेषणतया अन्वेति। अतः विशेष्यता व्यापारे वर्तते, विशेषणता फले वर्तते। अतः तद्धात्वर्थनिष्ठ नाम व्यापारनिष्ठ विशेष्यतानिरूपित प्रकारतावत्वमपि फले विक्लित्तौ वर्तते इति कृत्वा विशेषदलमपि तत्र वर्तते। अतः विक्लित्तिः फलम्। तद्धात्वर्थजन्यत्वे सति इत्यत्र जन्यत्वम् आरोपित अनारोपिता वा इति अन्यदेतत् इति वर्तते ग्रन्थे। अत्र तद्धात्वर्थः पचति स्थले फूत्कारादिव्यापारः तज्जन्यत्वम् अनारोपितं विक्लित्तो वर्तते, क्वचित् आरोपितं वर्तते। तत्र अकर्मकस्थले आस्ते इत्यादि अकर्मकस्थले घटः आस्ते इत्यादि अकर्मकस्थले तत्र सत्ता धात्वर्थः तत्र व्यापारः अध्यवसायः इति तत्र उक्तं वर्तते। अध्यवसायः इत्युक्तौ निश्चयः इत्यर्थः। फलस्य साधनत्वेन निश्चयः इत्यर्थः। तत्र अध्यवसायादिजन्यत्वं सत्तायाम् आरोपितं वर्तते, स्वाभाविकं न वर्तते। अतः जन्यता च आरोपिता अनारोपिता वा इति अन्यदेतत् इति ग्रन्थे उक्तम्। तत्र वृक्षात् पर्णं पतति इत्यत्र पतधातोः विभागजन्यसंयोगः अर्थः। इदानीं विभागजन्यसंयोगस्य फलत्वमिष्टं, विभागस्य वा संयोगस्य वा फलत्वं नेष्टम्। तद्धात्वर्थजन्यत्वे सति इति विशेषणदलं यदि नोपादीयते तर्हि विभागे अतिव्याप्तिः स्यात्। यतः तद्धात्वर्थनिष्ठविशेषतानिरूपितप्रकारतायाः तत्र सत्वात्, संयोगनिष्ठविशेषतानिरूपितप्रकारतायाः विभागे सत्वात् तद्धात्वर्थजन्यत्वं यदि दीयते तर्हि संयोगजन्यत्वं विभागे नास्ति इति कृत्वा नातिव्याप्तिः। यदि विशेषदलं नोपादीयते तद्धात्वर्थजन्यत्वं मात्रम् उपादीयते तदानीं संयोगे अतिव्याप्तिः। तत्रापि विभागजन्यत्वस्य सत्वात्। यदि विशेषदलम् उपादीयते तर्हि तद्धात्वर्थनिष्ठविशेषता इत्युक्तौ संयोगे वर्तते, तन्निरूपितप्रकारता पुनः संयोगे नास्ति इति कृत्वा नातिव्याप्तिः। अतः
विभागे संयोगे च फलत्ववारणार्थं विशेषणदलं विशेषदलं च उपात्तम्। यदि विभागः संयोगश्च फलं स्यात् तर्हि तदाश्रयत्वेन वृक्षात्पन्नं पतति इत्यत्र वृक्षस्य कर्मत्वापत्तिः दोषः। कर्मत्वेन तत्र द्वितीया स्यात् अयं दोषः। अतः अत्र केवलविभागस्य केवलसंयोगस्य च फलत्वं नास्ति, किन्तु विभागजन्यसंयोगस्य एव फलत्वं। चैत्रस्तण्डुलं पचति इति कर्तृप्रत्ययसंविहारस्थले कर्तृतिङ्स्थले तत्र व्यापारस्य विशेषतया भानं, परन्तु पक्वस्तण्डुलः इत्यादि कर्मकृत्प्रत्ययस्थले विक्लित्यादेः फलस्य विशेषतया भानं। तस्य फलत्वनिर्वाहाय लक्षणे कर्तृप्रत्ययसंविहारे इत्युक्तम्। अतः चैत्रस्तण्डुलं पचति इत्यत्र कर्तृप्रत्ययसंविहारे फलत्वं विक्लित्तौ आगतमिति कृत्वा अत्रापि पक्वस्तण्डुलः इति स्थलेपि विक्लित्तेः फलत्वम् अस्माभिः स्वीकर्तव्यम्। तथा च चैत्रः पचति इति कर्तृप्रत्ययसंविव्याहृत स्थलीय विशेषणतामाश्रित्य एव विक्लित्यादेः फलत्वनिर्वाहः इति सिद्धान्तः। तत्र फलस्य विशेषतया भानं कुतः अङ्गीकर्तव्यं, तत्रापि व्यापारस्य विशेषतया भानं कुतो नास्ति, नाम व्यापारस्य विशेष्यत्वं कुतो नाङ्गीक्रियते इत्युक्तौ तत्र बोधः कथं भवति इत्युक्तौ व्यापारजन्यविक्लित्याश्रयाभिन्नः तण्डुलः इति अबाधितः बोधः तत्र जायते। तदुपपत्त्यर्थं फलस्यैव विशेषता स्वीकर्तव्या। विक्लित्यनुकूल व्यापाराश्रयाभेदः तण्डुलादौ बाधितः। विक्लित्यनुकूल व्यापाराश्रयः चैत्रः भवति, तण्डुलः नैव भवति। अतः कर्म प्रत्यय संविहारस्थले फलस्य विशेषतया भानं स्वीकृतं। परन्तु इदं दीक्षितमतं निराकृतं नागेशोपाध्यायेन लघुमञ्जूषायां। तत्र धातोः फलव्यापारयोः विशिष्टैव शक्तिः एकैव शक्तिः। यदि पृथक् शक्तिः अङ्गीक्रियते तर्हि तयोः उद्देश्यविधेयभावेन अन्वयापत्तिः दोषः। परन्तु फलव्यापारयोः उद्देश्यविधेयभावः अस्माकं नाभिमतः। यदि पृथक् उपस्थितौ स्यातां तर्हि तयोः उद्देश्यविधेयभावेन अन्वयः स्यात्। अयि भोः, उद्देश्यविधेयभावेन अन्वये धातुजन्य तत्तद्बोधः प्रतिबन्धकः इति कल्प्यते, अतः नास्ति दोषः इत्युक्तौ तादृशप्रतिबन्धकत्वकल्पने गौरवं स्यात्। अतः नागेशोपाध्यायेन इदमुक्तं फलावच्छिन्नव्यापारे एव शक्तिः, विशिष्टे एव शक्तिः, फलावच्छिन्नव्यापारे एवं व्यापारावच्छिन्नफले च शक्तिः। कुत्र फलावच्छिन्नव्यापारबोधः भवति इत्युक्तौ कर्तृप्रत्ययसंविहारे भवति। कुत्र व्यापारावच्छिन्नफलबोधः भवति इत्युक्तौ कर्मप्रत्ययसंविहारे भवति इति तत्तत्प्रत्ययसंविहार एव तत्तद्बोधे नियामकः इति उच्यते। अतः चैत्रः तण्डुलं पचति इति कर्तृप्रत्ययस्थले फलावच्छिन्नव्यापारविशेष्यकशाब्दबोधः चैत्रेण तण्डुलः पच्यते, पक्वस्तण्डुलः इत्यादि कर्मप्रत्ययस्थले व्यापारावच्छिन्न फलविशेष्यकबोधः अङ्गीक्रियते। अयि भोः, इतः प्राक् इदमुक्तं यदि फलावच्छिन्नव्यापारः शक्यः स्यात् तर्हि फलावच्छिन्नव्यापारत्वं शक्यतावच्छेदकं भवति। यदि व्यापारावच्छिन्नफलं शक्यं स्यात् तदा व्यापारावच्छिन्नफलत्वं शक्यतावच्छेदकं भवति। गुरुशक्यतावच्छेदकक शक्तिद्वयकल्पना स्यात् गौरवमिति इतः प्राक् उक्तम्। इदं समाधानं। गौरवञ्च प्रामाणिकत्वात् न दोषावहम् इति। अतः विशिष्टशक्तिवादे गुरु शक्यतावच्छेदक प्रयुक्त गौरवमपि नापादनीयम्। इदानीं विशिष्टशक्तावेव लाघवम् इति प्रदर्श्यते।
फलव्यापारयोः पृथक्शक्तावेव गौरवमिति प्रदर्श्यते। तथा हि धातुरूपे पदे व्युत्पत्तिद्वयकल्पने गौरवं दोषः। व्युत्पत्तिः इत्युक्तौ कार्यकारणभावः। फलावच्छिन्न व्यापारविशेष्यकबोधे कर्तृप्रत्यय समविव्याहृत धातुजन्योपस्थितिः कारणम्। एवं व्यापारावच्छिन्न फलविशेष्यकबोधे कर्मप्रत्यय समविव्याहृत धातुजन्योपस्थितिः कारणम् इति कार्यकारणभावद्वयकल्पनमिति गौरवम्। एवं धातु अर्थद्वये फल पृथक् शक्तिकल्पनात् शक्तिद्वयकल्पनमिति च गौरवम्। किंच बोधजनकत्वं कुत्र वक्तव्यं? विषयेण संबद्धं यत् तत्रैव। विषयेण असंबद्धं स्यात् तत्र बोधजनकत्वं नैव वक्तव्यम्। घटपदस्य घटे शक्तिः इत्युक्तौ बोधजनकत्वं घटपदे वर्तते इत्युक्तौ तत्र विषयः घटः विषयसंबद्धः अथवा विषयसंबद्धं घटपदम्। अतएव विषयसंबद्धे घटपदे घटबोधजनकत्वम् उपपद्यते। विषय असंबद्धे बोधजनकत्वं तु नैव सम्मतम्। एवञ्च तत्तत् समभिव्याहार विशिष्ट धातौ तादृश धातु विषये विशिष्ट निरूपित तत्तत् समभिव्याहार विशिष्ट धातु निरूपित संबंध द्वय कल्पना इति अतिगौरवम्। अन्यथा नाम यदि विषय असंबद्धेपि बोधजनकत्वं स्वीक्रियते तदानीं पदशक्तेः उच्छेद प्रसंगः स्यात्। तत्रापि तत्तत् समभिव्याहारस्यैव कारणत्वम् उच्यताम्। कुतः घटपदस्य घटे शक्तिः स्यात्? अतः प्रकृते विशिष्ट निरूपित संबंधद्वय कल्पना प्रयुक्त गौरवं वर्तते। विशिष्ट शक्तौ कथं लाघवं पृथक् शक्तौ कथं गौरवम् इति मया विव्रियते। धातोः फलव्यापारयोः पृथक् शक्तौ इतः प्राक् मया उक्तं कर्तृप्रत्यय समभिव्याहार विशिष्ट धातुस्थले तादृश विशिष्ट निरूपित संबंधः ये व्यापारे वक्तव्यः। एवं कर्म प्रत्यय समभिव्याहार विशिष्ट धातुस्थले तादृश विशिष्ट निरूपित संबंधः विषये फले च संबंधः स्वीकर्तव्यः। एवं रीत्या संबंधद्वय कल्पनायुक्तं गौरवम्। यदि तादृश विशिष्ट निरूपित संबंध कल्पनाम् अकृत्वा समभिव्याहारस्यैव नियामकत्वे पदशक्तेः उच्छेद प्रसंगः तत्रापि तत्तत् पद समभिव्याहारस्यैव बोधजनकत्व संभवात् पद संबंधस्य विषये कल्पनाभावे पदे तत्तदर्थशक्तेः उच्छेद प्रसंगः स्यात्। अतः धातोः फलव्यापारयोः विशिष्ट शक्ति कल्पना एव उचिता न तु पृथक् शक्तिः। एवं अन्यत्रापि जाति व्यक्ति शक्त्यादौ पृथक् शक्ति कल्पना निरसनीया इति मंजूषायाम् उक्तम्। अतः अयं सिद्धान्तः धातोः फले व्यापारे च विशिष्ट शक्तिः अंगीक्रियते एकैव शक्तिः न तु पृथक् शक्तिः इति मंजूषायां प्रतिपादितः सिद्धान्तः।